ओम श्री गणेशाय नमः। ओम श्री गुरुभ्यो नमः। कृष्णाय वासुदेवाय देवकीनंदनाय च नंदगोपकुमाराय गोविंदाय नमो नमः। Namaste, very good evening. Today, being the auspicious Ekadashi day, the children of our Sai online classes are going to recite the divine Bhagavad Gita shlokas from various chapters. Let's listen to the chanting and immerse into the Bhakti Rasa and get the blessings of Shri Shri Radha Govinda. Jai Shri Krishna. राधे कृष्णा नमस्ते। अथ प्रथमोऽध्यायः अर्जुन विषाद योगः। धृतराष्ट्रोवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेदायुत्सवः मामकाः पाण्डवाश्चैव किमकुर्वत सञ्जय। सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकं व्योधं दुर्योधनस्तथा आचार्यमुत संगम्य राजा वचनमब्रवीत् पश्येतां पाण्डुपुत्राणाम् आचार्यमतीं च योधां द्रुपदपुत्रेण तव शिष्येन धीमता। अत्र शूरा महेश्वासा भीमार्जुनसमायुधि युयुधानो विराडश्च द्रुपदश्च महारथाः धृष्टकेतुशेकितानः काशीराजश्च वीर्यवान् पूजित कुन्तिभोजश्च शैब्यश्च नरपुङ्गवः युधामन्युश्च विक्रान्त उत्तमोऽजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथाः। अस्माकं तु विशिष्टाये तानि बोधद्विजोत्तम नायक मम सैन्यस्य संज्ञातं तान् ब्रवीमि ते। भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदत्तस्तथैव च आयनेषु च अन्ये च बहवः शूरा मरुते त्यक्तजीविताः नानाशस्त्रपराणाः सर्वे युद्धविशारदाः अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं त्वमेतेषां बलं भीष्माभिरक्षितम् अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि। तस्य सञ्जनयन् हर्षं कुर्विद्य पितामहः सिंहनादं विनद्योजे शङ्खं तद्मो प्रतापवान् ततः शङ्खाश्च भैर्यश्च पनवानकगोमुखाः सहसैवाभ्यहन्यन्त सशब्दस्तुमुलो भवन्तः ततः श्वेतर्हययुक्तमतिस्यन्दने स्थितौ माधवा पाण्डवाश्चैव दिव्यो शङ्खौ प्रतत्मतुः पाञ्चजन्यं ऋषिकेषु देवदत्तं धनञ्जयः पौण्ड्रं तन्मो महाशङ्खं भीमकर्माविकोदरः अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सहदेवश्च सुकोशमणिपुष्पकौ काश्यश्च परमेश्वासः शिखण्डी च महारथाः धृष्टद्युम्नो विराटश्च सात्यकिश्च अपराजितः सघोषोद्धतराष्ट्राणां हृदयानि यदारयत् नभश्च पृथिवीं चैव तुमुलोऽभ्यनुनादयन् अथ व्यवस्थितान् दृष्ट्वा धातराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डव ऋषिकेशं तदा वाक्यम् इदमाह महीपते। अर्जुन उवाच सेनयोः उभयोर्मध्ये रथं स्थापयितुमेच्छत यावदेतान् निरीक्ष्येऽहं योद्धुकामान् अवस्थितान् कर्मया स योद्धव्यम् अस्मिन् रणसमुद्यमे योत्स्यमानान् वीक्ष्येऽहं ये तेऽत्र समागताः धातराष्ट्रस्य दुर्बुद्धे प्रियचिकीर्षवः। नमस्ते, थैंक यू। नमस्ते, राधे कृष्ण। संजय उवाच एवमुक्तो ऋषिकेशो
गुडाकेशन भारताः सेनयोरुभयोर्मध्ये स्थापवित्तरतोत्तमन् भीष्मद्रोण प्रमुखतः सर्वेषां च महेक्षितान् उवाच पार्थ पश्येतान् समवेतान् कुरूनिति तत्र पश्यत् स्थितान् पार्थ पितॄन् अथ पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखींस्तथा शुशुरान् सुहृदश्चैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेय सर्वान् बन्धूनवस्थितान् कृपया परयाविष्टो विषीदन् इदमब्रवीत् अर्जुन उवाच दृष्ट्वेमं स्वजनं कृष्ण युत्सों समुपस्थितं सिदन्ति मम गात्राणि मुगं च परिशुष्यति वेपतुश्च शरीरे मे रोमहर्षः जायते गाण्डीवं शंसते हस्त्वा त्वक्चैव परिदह्यते न च शक्नोमि व्यवस्थातुं भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयो न पश्यामि हत्वा स्वजम् आहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किं नो राजेन गोविन्द किं भोगै जीवितेन वा येषानर्थे काङ्क्षितं नो राज्यं भोगसुखानि च तैमे अवस्थिता युद्धे प्राणां त्यक्त्वा धनानि च आचार्य पितरः पुत्रास्तथैव च पितामहाः मातुलाः श्वशुराः पौत्राः शालाः सम्बन्धिस्तथा हेतान् हन्तुमिच्छामि नदोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेतो किं नो मही कृते निहत्य धार्तराष्ट्रेण कापि तृषा जनार्दन. Thank you, Radhe Krishna. Namaste, Radhe Krishna. My name is Sai Ganesh. Sloga Chapter 3 Karma Yoga. Om Shri Paramatmane Namaha. अथ तृतीयोऽध्यायः कर्मयोगः. अर्जुन उवाच ध्यायसि के कर्मणस्ते मता बुद्धिर्तमात्रेण तत्त्वं कर्मणि योजयेम नियोजयसि केशन यामिष्टेनेव वाक्येन बुद्धिं मोहयसि मे तदेकं वनिष्यत्य येन श्रेयो वनाप्नुयात्. श्रीभगवानुवाच लोकेऽस्मिन् दिव्यानुष्ठा पुरा प्रोक्ता मया पद ज्ञानयोगेन संयम कर्मयोगेन योमिदा न कर्मणा दृढाम्ब ऐश्वर्यं पुरुषोऽश्नुते न च धन्यसनदेव सिद्धिं अवय कष्टति. Thank you. Radhe Krishna. Chapter 3 Karma Yogam Shlokas 1 to 15. Om Shri Paramatmane Namaha. Atha Tritiyodyayah Karma Yogaha. Arjuna Uvacha Jayasi Chet Karmanaste Mata Buddhir Janardana Tatkim Karmani Gore Mam नियोजयसि केशव व्यामिश्रेणेव वाक्येन बुद्धिं मोहयसीव मे तदेकं वद निश्चित्य येन श्रेयोऽहमाप्नुयाम्. श्रीभगवानुवाच लोकेऽस्मिन् विविधानि स्था पुरा प्रोक्ता मया नघ ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनाम् न कर्मणामनारम्भात् नैष्कर्म्यं पुरुषोऽश्नुते न च सन्न्यस्सनादेव सिद्धिं समधिगच्छति. न हि कश्चिच्चनमपि जातु तिष्ठन्त्यकर्मकृत् कार्यते ह्यवसः कर्म सर्वः प्रकृतिजैर्गुणैः कर्मेन्द्रियाणि संयम्य य आस्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचार स उच्यते. यस्त्विन्द्रियाणि मनसा नियम्यारपटेर्जुनैः कर्मेन्द्रियैः कर्मयोगम् असक्तः स विशिष्यति. नियतं कुरु कर्म त्वं कर्म ध्यायो ह्यकर्मणः शरीरयात्रापि च तेन प्रसिद्ध्येन कर्मणः
ज्ञातात् कर्मणोऽन्यत्र लोकोऽयं कर्मबन्धनः तदर्थं कर्म कौन्तेय मुक्तः सङ्गः समाचर सह यज्ञा प्रजा सृष्ट्वा पुरोवाच प्रजापतिः अनेन प्रशविष्यध्वम् ईशवोस्त्विस्त्वकामधुक् देवान् भावयतानेन ते देवा भावयन्तु वः परस्परं भावयन्तः श्रेयः परमवाप्स्यत इष्टान् भोः ओ देवा दास्यन्ते यज्ञभाविताः तैर्दत्तानः प्रदायेभ्यः यो भुङ्क्तेस्तेन एव च यज्ञशिष्टाशिना सन्तः मुच्यन्ते सर्वकिल्बिषैः भुञ्जते त्वेत्वकं पापाये पचन्त्यात्मकारणात् अन्नाद् भवन्ति भूतानि पर्जन्यादन्नसम्भवः यज्ञात् भवति पर्जन्यो यज्ञकर्मसमुद्भवः कर्म ब्रह्मोद्भवं वृत्ति ब्रह्माक्षरसमुद्भवः तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम्। थैंक यू राधे कृष्ण। नमस्ते। एवं प्रवर्तितं चक्रं नानुवर्तति अयः अगायुरिन्द्रियारामो मोहं पार्थ स जीवते यस्मान्मारतिरे वच्य आत्मतत्त्वस्य मानवः आत्मन्येव च सन्तुष्टा तस्य कार्यं न विद्यते नैव तस्य कृते नातो न कृतेनेह कश्चन न चास्य सर्वकभूतेषु कश्चिदर्थव्यपाशयः तस्मात् असक्त सततं कार्यं कर्म समाचर असक्तो व्याचरन् कर्म परमाप्नोति पुरुषः कर्मणैव हि संसिद्धिम् आश्रिता जनकादयः लोकसङ्ग्रहम् एवापि सम्पस्यां कर्तुमर्हसि यद्यत् आचरति श्रेष्ठ तत्तद्देवेदरो जनः स यत् प्रमाणं कुरुषे लोकतत् अनुवर्तते न मे पार्थास्ति कन्तव्य शिशुलोकेषु किञ्चन नानवाप्तम् अवाप्तव्यं वर्त एव च कर्मणि यदीहं न वर्तेयं जातु कर्मण्य अतन्त्रितः मम वर्तमानो वर्तन्ते मनुष्या पार्थ सर्वशः उत्सीदेयुरिमे लोका न कुर्यां कर्म चेतसा शङ्करस्य कृते कर्तायां पहन्य इमा प्रजाः शट्टा कर्मण्य विद्वांसो यथा कुर्वन्ति भारत कुर्याद् विद्वांसता शट्टस् चिकीर्षुर्लोकसङ्ग्रहम्। हरे कृष्ण। नमस्ते। न बुद्धिभेदं जनयेदज्ञानं कर्म संगिना जोषयेत् सर्वकर्माणि विद्वान् युक्तः समाचरन् प्रकृतेर्क्रियमाणानि गुणैः कर्माणि सर्वशः अहङ्कारविमूढात्मा कर्ताहमिति मन्यते तत्त्ववित्तु महाबाहो गुणकर्मविभागयोः गुणागुणेषु वर्तन्त इति मत्वा न सज्जते प्रकृतेर्गुणसम्मूढा सज्जन्ते गुणकर्मसु तान् कृत्स्नविदो मन्दान् कृत्स्नविन्न विचालयेत् मयि सर्वाणि कर्माणि संस्तभ्यात्मानचेतसा निराशीर्निर्ममो भूत्वा युध्यस्व विकटज्वरः ये मे मतमिदं नित्यम् अनुतिष्ठन्ति मानवा श्रद्धावन्तु न सूयन्तु मुष्यन्ते तेऽपि कर्मभिः ये त्वेतदभ्यसूयन्तु नानुतिष्ठन्ति मे मतन् सर्वज्ञानविमूढां स्तान् विद्धि नष्टा अचेतसा सदृशं चेष्टते स्वस्व प्रकृते ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रह किं करिष्यति इन्द्रियस्येन्द्रियस्याते रागद्वेष व्यवस्थितौ तयोर्न वशमागच्छेतौ हस्य परिपन्थिनौ श्रेयान् स्वधर्मे विगुणः परधर्मो
परधर्मो स्वनुष्ठितात् स्वधर्मे निधनं श्रेय परधर्मो भयावहः। राधे कृष्ण। नमस्ते। ओम श्री परमात्मने नमः। अथ तृतीयोऽध्यायः कर्मयोगः। अर्जुन उवाच अथ केन प्रयुक्तोऽयं पापं चरति पूरुषः अनिच्छमपि वार्ष्णेय बलादिव नियोजनः। श्रीभगवानुवाच काम ईश क्रोध ईश रजोगुणसमुद्भवः महाशनो महापाप्मा विद्येनम् इह वैरिणम्। धूमेनाव्रियते वह्निर्यथाधार्षो मलेन च यतोऽल्बेनावृतो गर्भस्तथा तेनेधमावृतम्। आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पूरेणानलेन च। इन्द्रियाणि मनोबुद्धिर्अस्य अधिष्ठात्मनाम् उच्यते एतैर्विमोहयत्येष ज्ञानमावृत्य देहिनां। तस्मात् त्वम् इन्द्रियाणादौ नियम्य भरतर्षभ पाप्मानां प्रजहिह्येनं ज्ञानविज्ञाननाशनम्। इन्द्रियाणि पराण्यहुरिन्द्रियेभ्यः परं मनः मनसास्तु परा बुद्धिर्यो बुद्धे परतास्तु सः। एवं बुद्धे परं भूत्वा संस्तभ्यात्मानमात्मनः जहि शत्रुं महाबाहो कामरूपं दुरासदम्। ॐ तत्सत्। इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अथ तृतीयोऽध्यायः कर्मयोगः। थैंक यू। नमस्ते। ओम श्री परमात्मने नमः। अथ चतुर्थोऽध्यायः ज्ञानकर्म संन्यासयोगः। श्री भगवानुवाच इमं विवस्वते योगं प्रोक्तवानहमव्ययम् विवस्वान्मनवे प्राह मनुरिक्ष्वाकवे ब्रवीत्। एवं परम्परा प्राप्तम् इमं राजर्षयो विदुः सकाले नेह महता योगो नष्टः परन्तप स एवायं मया तेद्य योगः प्रोक्तः पुरातनः भक्तोऽसि मे सखा चेति रहस्यं एतदुत्तमम्। अर्जुन उवाच अपरं भवतो जन्म परं जन्म विवस्वतः कथमेतद्विजानीयां त्वमादौ प्रोक्तवानिति। श्रीभगवानुवाच बहूनि मे व्यतीतानि जन्मानि तव चार्जुन तान्यहं वेद सर्वाणि न त्वं वेद परन्तप। अजोऽपि सन्नव्ययात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवाम्यात्ममायया। यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहं। परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे। जन्म कर्म च मे दिव्यम् एवं यो वेत्ति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नैति मामेति सोऽर्जुन। वीतरागभयक्रोधा मन्मया मामुपाश्रिताः बहवो ज्ञानतपसा भूता मद्भावमागताः ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहम्। मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः काङ्क्षन्तः कर्मणां सिद्धिं यजन्त इह देवताः। क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा चातुर्वर्ण्यं मया सृष्टं गुणकर्म विभागशः तस्य कर्तारमपि मां विद्य कर्तारमव्ययम्। न मां कर्माणि लिम्पन्ति न मे कर्मफले स्पृहा इति मां योऽभिजानाति कर्मभिर्न स बध्यते। एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात् त्वं पूर्वै पूर्वतरं कृतम्। राधे कृष्ण। गो। नमस्ते। राधे कृष्ण। ओम श्री परमात्मने नमः। अथ द्वादशोऽध्यायः भक्तियोगः। अर्जुन उवाच एवं सततयुक्ता ये भक्तस्त्वां पर्युपासते ये चापि अक्षरम् अव्यक्तं तेषां के योगवित्तमाः।
श्रीभगवानुवाच मया वेशमनोऽयमं नित्ययुक्त उपासते श्रद्धया परयोपेता देवयुक्तमामताः ये त्वमक्षरमनिर्देशम् अव्यक्तं पर्युपासते सर्वत्रागमचिन्त्यं च कुटस्थम् अचलं ध्रुवम् साम्येन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसा अव्यक्ता हि गतिर्दुःखम् देहवद्भिरवाप्यते ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्परात् अनन्येनैव योगेन मां ध्यायन्ते उपासते तेषाम् अहं समुद्धात मृत्युसंसारसागरात् भवामि नाचिरात् पाता मायावेशितचेतसाम्। जय श्री राम। नमस्ते। नमस्ते। मय्येव मन आदत्स्व मयि बुद्धिं निवेशय निवशिष्यसि मय्येव अत ऊर्ध्वं न संशयः अत चित्तं समादातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय अभ्यासेऽप्यसमर्थोऽसि मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि अतैतदप्यशक्तोऽसि कर्तुं मद्योगमाश्रितः सर्वकर्मफलत्यागं त्यागच्चान्तेरनन्तरं श्रेयो हि ज्ञानमभ्यासात् ज्ञानाद् विशिष्यते श्रेयो हि ज्ञानमभ्यासात् ज्ञानाद् विशिष्यते ध्यानात् कर्मफलत्यागच्चान्तेरनन्तरम् अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कारः समदुःखसुखक्षमी सन्तुष्टः सततं योगी यतात्मा दृढनिश्चयः मय्यर्पितमनो बुद्धिः यो मद्भक्तः समे प्रिय। राधे कृष्णा। नमस्ते। यस्मान्नोद्विजते लोको लोकान्नोद्विजते च यः हर्षामर्षभयोद्वेगैर्मुक्तो यः स च मे प्रियः अनपेक्ष शुचिर्दक्ष उदासीनो गतव्यतः सर्वारम्भ परित्यागी यो मद्भक्तः स मे प्रियः यो न हृष्यति न द्वेष्टि न शोचति न काङ्क्षति शुभाशुभ परित्यागी भक्तिमान्यः स मे प्रियः समः शत्रौ च मित्रे च तथा मानापमानयोः शीतोष्णसुखदुःखेषु समः सङ्गविवर्जितः तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टो येन केनचित् अनिकेतस्थिरामतिर्भक्तिमान् मे प्रियो नरः ये तु धर्मामृतमिदं यथोक्तं पर्युपासते श्रद्धानमत्परमा भक्तस्ततीव मे प्रियः। ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु
ब्रह्मविद्यायां योगशास्त्रे इति श्री अर्जुनसंवादे 12ोऽध्यायः। राधे कृष्ण। यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्ध्रुवा नीतिर्मतिर्मम। ओम तत्सत्। राधे कृष्ण। थैंक यू।